श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीऋणविमोचन नरसिंहस्तोत्रम्। देवताकार्यं सिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये। देवताकार्यं सिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहमहावीरं नृसिंहं महावीरं नमामि गुणमुक्तये। लक्ष्यां लिङ्गितवामाङ्गे भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि गुणमुक्तये। लक्ष्यां लिङ्गितवामाङ्गे भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि गुणमुक्तये। अन्त्रमालाधरं शङ्खचक्रस्याजायुधधारिणं चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापभग्नं गत्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापभग्नं गत्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनाथेन महता दिक्तन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिक्तन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरवितारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरवितारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। गृहग्राहैः पीडितानां भक्तानाम् अभयप्रदम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्राहैः पीडितानां भक्तानाम् अभयप्रदं श्रीनृसिंहं महावीरं नमामि गुणमुक्तये। वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। ययितं पदते नित्यं ऋणमोचनसंहितम् अनृणी जायते सत्यो धनां शीघ्रमवाप्नुयात्। ययितं पतते नित्यं ऋणमोचनसंहितम् अनृणी जायते सत्यो धनं शीघ्रमवाप्नुयात् इति। वेदव्यासविरचितम् इति श्रीवेदव्यासविरचितं गुणमोचन श्रीनृसिंहस्तोत्रं सम्पूर्णम्। हरिः ओम् तत्सत्।